ओम मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीनं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र अजन्तपुल्लिङ्गप्रकरणे भवामः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 88तमः पाठः अथवा 88तः पाठः गतपाठः प्रवृत्तः। अस्मिन् पाठे वयं तत्र सर्वादौ प्रकृतिवदनुकरणं भवति इत्यत्र विचारं दृष्टवन्तः। तत्र प्रकृतिवदनुकरणम् इति परिभाषा अनित्या, अर्थात् नापि प्रवर्तते। तर्हि अनित्यत्वात् तस्याः अप्रवृत्तिं पुरस्कृत्य तत्र प्रकृतिवत् अनुकरणं न भवति इति कृत्वा तत्र ऋत इद्धातोः इत्यस्य सूत्रस्य अपि प्रवृत्तिः तत्र न भवति इति अस्माभिः पठितं। तर्हि प्रवृत्तिः न भवति इति कृत्वा ऋदुष्णस्फुरदंसोनेः साञ्च ऋतों सर्वनामस्थानयोः इत्यत्र तपरकरणसामर्थ्यात् तत्र अनङ् अपि च गुणः अपि न भवति। ऋतिद्धातुः इत्यनेन इदादेशस्तु न भवति, परन्तु अनङपि न भवति, गुणः अपि न भवति। कुतः? यतः दीर्घ ऋकारान्तत्वम् अस्य अत्र वर्तते धातोः। अतः कृः क्रौक्रः कृं क्रौकृं क्राक्रे इत्यादीनि रूपाणि तत्र भवन्ति इति, इत्यादीनि रूपाणि अपि भवन्ति इति अस्माभिः तत्र गतपाठे पठितं। तदनन्तरं लकारान्ताः शब्दाः अस्माभिः पठिताः। तत्र विशेषेण गम्ल शक्ल इति धातुद्वयस्य अनुकरणं विधाय तस्य अनुकरणस्य एव रूपाणाम् अस्माभिः पठनं तत्र कृतं। तत्र गम्ल शक्ल अनयोः अनुकरणे अनङ् भवति, गमाशका इत्यादीनि रूपाणि भवन्ति इति तत्र उक्तं। गुणविषये तु लपरत्वं भवति। गमलौ गमलः गमलं गमलो गं मृन् इति इत्यादीनि रूपाणि भवन्ति। गम्ला गम्ले ङसिङसोः तु ऋतुत् इत्यनेन उत्वे सति लपरत्वे च सति संयोगान्तलोपे च सति गमुल् शकुल् इत्यादीनि रूपाणि भवन्ति इति तत्र क्रमशः अस्माभिः दृष्टम्। द्वितीया बहुवचने तत्र दीर्घः न भवति लुवर्णस्य इति कृत्वा ऋ इत्येव आगच्छति इति दृष्टम्। ततश्च लुकारान्तेषु शब्देषु एतावानेव विशेषः अस्माभिः तत्र पठितः। ततः एकारान्ताः शब्दाः अधुना अस्माभिः पठ्यमानाः वर्तन्ते। गतपाठे तावत् एकः शब्दः से, अपरः शब्दः स्मृते इति, इनासः वर्तते इति सेः इति तत्र पठितम्। तत्र सेः सयौसयः इति प्रथमाविभक्तेः एकवचने रूपाणि साधितानि। एवमेव स्मृतः इहि येन सः स्मृतेः इति अपरः एकारान्तः शब्दः अपि तत्र अस्माभिः पठितः। तत्र स्मृतयौ स्मृतयः, स्मृतेः स्मृतयौ स्मृतयः इत्येवं रीत्या प्रथमाविभक्तेः रूपाणि अस्माभिः दृष्टानि। तत्र सेः इत्यत्र एकादेशस्य पूर्वान्तत्वात् से इत्यस्य अव्ययत्वात् अव्ययादाप्सुकः इत्यनेन लुक् भवति इति शङ्का तु न कर्तव्या। तत्र समाधानमुक्तम्। अव्ययमिति महासंज्ञया लिङ्गाद्यनन्वितार्थकस्य एव अव्ययत्वात्। अत्र तु लिङ्गत्वे लिङ्गसम्बन्धः कश्चन वर्तते, अतः कृत्वा अव्ययत्वम् अस्य पूर्वान्तवद्भावे सत्यपि न भवितुमर्हति।
अतः अव्ययत्वम् अत्र नास्ति, अनव्ययत्वमेव वर्तते। अतः सुप्रत्ययः यः भवति तस्य लोपः न भवति। अव्ययादाप्सुकः इत्यनेन सह लोपं न प्राप्नोति, अपि तु तत्र सस्य ऋत्वविसर्गे सति सेः इत्येव रूपं तत्र लब्धं भवति। समीचीनम्। ततः व्याख्यातरा उक्तम् अजादौ अयादेशं मत्वा आह सयौ सयः इति। नाम प्रथमाविभक्तेः द्विवचने अजादिप्रत्ययः परतः भवति, अतः अयादेशः भवति एचो यवायावः इत्यनेन। बहुवचने अपि अयादेशः भवति सयः, सयौ सयः। एवमेव स्मृते इति रूपस्यापि स्मृतयौ स्मृतयः इति इमानि रूपाणि प्रथमाविभक्तेः एकवचने भवन्ति इति तत्र उक्तम्। एतावान् च विषयः अस्माभिः पाठे तत्र पठितः। अधुना तावत् तत्र अस्माभिः अजन्तपुल्लिङ्गप्रकरणस्य अग्रिमस्य 89तमस्य पाठस्य तत्र आरम्भः क्रियते। तत्र 89तमे पाठे अस्माभिः इदानीम् अग्रे व्याख्यायाः पङ्क्तिः इत्थमारभ्यते। कथयति सः एङ् ह्रस्वात् इति सम्बुद्धिलोपः इति। अत्रापि कश्चन विशिष्टः विचारः व्याख्यात्रा क्रियमाणः वर्तते। नाम प्रथमाविभक्तिः साधिता, अधुना सम्बोधनं वर्तते। सम्बोधनस्य प्रथमाविभक्तेः एकवचने किं रूपं स्यात् एकारान्तस्य अस्य शब्दस्य इति चेत् हे से इत्येव भवति। से इत्येव भवति। सम्बुद्धिः न श्रूयते, सम्बुद्धेः लोपः भवति। केन? एङ् ह्रस्वात् सम्बुद्धेः इत्यनेन सूत्रेण लोपः भवति। यतः से इत्यत्र एङ् अस्ति एव, अतः ततः परतः विद्यमानः यः सु वर्तते, हल् रूपः तस्य स इति यः अवशिष्यते, तस्य लोपः भवति। हे से इति सम्बोधने भवति। सम्बोधनद्विवचने हे सयौ, बहुवचने हे सयौ, हे सयः। एवमेव स्मृते इति शब्दस्यापि हे स्मृते, हे स्मृतयौ, हे स्मृतयः इत्येवं रूपाणि भवन्ति। समीचीनम्। ततः अग्रे कथयति। तत्र हे यद्यपि मूले तु सयौ सयः स्मृतेः स्मृतयो स्मृतयः इत्येवम् उक्त्वा इत्येदन्ताः नाम एते एकारान्ताः शब्दाः सम्पन्नः, परन्तु व्याख्यात्रा अत्र एकारान्तशब्दानां विषये कश्चन विशेषः अस्ति उच्यमानः। सः विशेषः अस्माभिः अधुना अत्र द्रष्टव्यः वर्तते। सम्यक् कथयति नन्वेवं सति हे हरे इत्यत्र सम्बुद्धिलोपो न स्यात्। कुतः तदुच्यमानमस्ति नाम हे हरे इत्यत्र सम्बुद्धिलोपः न स्यात्। वस्तुतः अस्माभिः तत्र सम्बुद्धेः लोपः कृतः। हे हरे इत्येव साधितं, न तु हे हरेः। तत्र सम्बुद्धिः न भवति, सम्बुद्धिः लोपं प्राप्नोति। कथयति सम्बुद्धिं परनिमित्तम् आश्रित्य, सम्बुद्धिः यः वर्तते सुप्रत्ययः इति तं परतः निमित्तभूतम् आश्रित्य प्रवृत्तस्य गुणस्य, एवं खलु तत्र ह्रस्वस्य गुणः इत्यनेन खलु गुणः प्रवर्तते। क्व? हरे इत्यत्र हरिसु इति स्थितिः भवति। ह्रस्वस्य गुणः इत्यनेन सम्बुद्धिपरतः ह्रस्व इकारस्य गुणः भवति इति खलु अस्माभिः पूर्वं पठितम्। अतः नाम अत्र गुणः कं निमित्तीकृत्य समुत्पन्नः? सम्बुद्धिं निमित्तीकृत्य समुत्पन्नः। नाम परतः सुप्रत्ययः वर्तते, अतः गुणः सञ्जातः, अन्यथा न भवति स्म। एवं खलु कथयति परनिमित्तं सम्बुद्धिं परनिमित्तम् आश्रित्य प्रवृत्तस्य गुणस्य, नाम गुणः यः प्रवृत्तः तस्य
सम्बुद्धिविघातकं सुलोपं प्रति। सम्बुद्धेः विघातकः कः? नाम लोपः एव तस्य विघातः खलु। सुलोपं प्रति सन्निपातपरिभाषया निमित्तत्वायोगात्। सन्निपातलक्षणो विधिनिमित्तं तद्विघातस्य। अतः अत्र यः ए अर्थात् गुणरूपः यः ए सम्बुद्धिमाश्रित्य उत्पन्नः वर्तते, सः ए तस्य सम्बुद्धिवर्णस्य स इत्यस्य विघाताय निमित्तं न भवति इति सन्निपातपरिभाषया उच्यते। एवं खलु? तर्हि तस्य विघातकाय निमित्तं न भवति तर्हि तु तत्र सम्बुद्धेः श्रवणं स्यात् सस्य ऋत्वविसर्गे सति हे हरेः इति रूपं स्यात् वा न वा? अग्रे कथयति न चैवं सति एङ्ग्रहणवैयर्थ्यं शङ्क्यं। सन्निपातपरिभाषा अपि प्रवृत्ता अथवा प्रवर्तते यदि तर्हि तु एङ्ग्रहणं व्यर्थं खलु। क्व एङ्ह्रस्वात् सम्बुद्धेः। एवं खलु? तत्र व्यर्थमपि कुतः स्यात् तदेव कथयति न चैवं सति एङ्ग्रहणं वैयर्थ्यं शङ्क्यं हे से इत्यत्र चरितार्थत्वात्। नाम हे से इत्यत्र एङ्ग्रहणस्य चारितार्थ्यमस्ति एव खलु। अत्र यः एवर्णः लब्धः वर्तते सः सम्बुद्धिं निमित्तीकृत्य नोत्पन्नः वर्तते। तस्य उत्पत्तौ सम्बुद्धिः कारणं न भवति। एवं खलु? अतः तत्र व्याख्यात्रा न पूर्वपक्षिणा स्वकीयः विषयः अत्र दृढः कृतः वर्तते। नाम सन्निपातपरिभाषा न प्रवर्तते इति तदा वक्तुं शक्यते स्म यदि तत्र एङ् ग्रहणस्य अन्यत्र प्रयोजनमेव न भवति स्म। अस्य तु प्रयोजनमत्र वर्तते एव हे से इत्यादिषु। एवं खलु? परन्तु वस्तुतः अयमपि सिद्धान्तः न युक्तः यद् मया अधुनैव उक्तः। कुतः? यतोहि एङ्ग्रहणं यदि व्यर्थं स्यात् सन्निपातपरिभाषायाः तत्र प्रवृत्तिः स्यात् नैव सन्निपातपरिभाषायाः यदि प्रवृत्तिः स्यादेव इति स्यात् तर्हि एङ्ग्रहणं व्यर्थं खलु स्यात्। एवं खलु? तर्हि एतादृशाः अदृढाः नाम सुदृढता न वर्तते पूर्वपक्षिणः आक्षेपे। अतः तस्य कृते उत्तरं दीयमानम् अस्ति अग्रे। यदि भवान् एवं कथयन् अस्ति इति चेत् शृणु, श्रवणं कुरु, शृणु, भ्रान्तोऽसि, समाधानं शृणु। कथयति हे हरे इत्यत्र सम्बुद्धिरूपस्य स्वोपजीव्यगुणविघातत्यमेव न भवति, विघातत्यम् एव नास्ति। नाम हे हरे इत्यत्र सम्बुद्धिरूपस्य नाम सम्बुद्धिः संज्ञकः यः वर्तते सुप्रत्ययः, सम्बुद्धिसंज्ञकः यः वर्तते स्वप्रत्ययः, सुप्रत्ययः। हे हरे इत्यत्र सम्बुद्धिरूपस्य स्वोपजीव्यगुणविघात्यत्वमेव नास्ति। नाम तत्र विद्यमानः नाम हे हरे सु इत्यवस्थायां यः हरे इत्यत्र एकारः वर्तते यः तं सम्बुद्धिम् आदाय उत्पन्नः वर्तते सः यः उज्जीवितः वर्तते सु इत्यनेन सः एकारः हरे इत्यत्र विद्यमानः एकारः तस्य एकारस्य तत्र नाम एकाररूपगुणस्य तत्र विघात्यत्वमेव
विघात्यत्वम् एव नास्ति। नाम सु इत्यस्य विघात्यत्वम् एव नास्ति, एवं खलु इति अभिप्रायः पङ्क्तेः। पुनः पश्यन्तु, हे हरे इत्यत्र सम्बुद्धिरूपस्य स्वोपजीव्यगुणविघात्यत्वमेव नास्ति। नाम स्वस्य उपजीव्यः यः वर्तते, कः गुणः, तस्य गुणस्य विघात्यत्वमेव नास्ति। नाम सः सः गुणः सु इत्यस्य विघातं कुर्यात् इति एतादृशी तस्मिन् योग्यता एव नास्ति, एवं खलु। सन्निपातपरिभाषां पुरस्कृत्य आक्षेपं भवान् तदा कुर्यात् यदि तत्र तादृशं यदि स्यात्, तस्य नाम तादृशविघात्यत्वं तस्मिन् स्यात् यदि। तर्हि भवन्तः शङ्कां कुर्युः, तर्हि सुप्रत्ययः तु तत्र न तिष्ठति, तस्य तु लोपः भवत्येव खलु एङ्घ्रस्वासम्बुद्धेः इत्यनेन। सत्यं, सा शङ्का उचिता अस्ति, तथापि तस्य विघात्यत्वं नास्ति। नाम सः एकारः तस्य सु इत्यस्य विनाशं कर्तुं कारणं न भवति, यतः तस्य एकारस्य विनाशः एव न जायते इत्युच्यते। कुतः कथयति अग्रे, सत्यपि तल्लोपे, तस्य लोपे, तल्लोपे, तस्य कस्य लोपे, सु इत्यस्य लोपे, सत्यपि प्रत्ययलक्षणम् आश्रित्य सम्बुद्धिसत्त्वात्, प्रत्ययलोपे प्रत्ययलक्षणम् इति पठितं खलु। प्रत्ययलक्षणत्वम् अत्र आश्रीयते, अतः प्रत्ययलक्षणम् आश्रित्य सम्बुद्धिसत्त्वं, नाम तस्य सम्बुद्धेः सत्त्वं, सम्बुद्धेः विद्यमानता तत्र भवत्येव। लोपे सति तस्य नाशः जातः, नाम तस्य अस्तित्वमेव नास्ति इति नास्ति खलु, अदर्शनं केवलं जातं वर्तते। सम्बुद्धिस्तु तथैव तत्र वर्तते सुप्रत्ययः इति कथयति, तेन गुणस्य निर्बाधत्वात्। अतः तत्र गुणः यः भवति सः अपि निर्बाधः भवति, गुणः अत्र प्रवर्तते एव, तस्य च विघात्यत्वमपि नास्ति सोः इत्यस्य। नाम ततः लोपः जातः अस्ति, सः प्रत्ययलक्षणत्वेन तत्रैव तिष्ठति, तस्य नाशः न भवति इति भावः। समीचीनम्। अग्रे कथयति, केचित् गुणात् सम्बुद्धेः इत्यनुक्त्वा एङ्घ्रस्वात् सम्बुद्धेः इत्युक्तेः सन्निपातपरिभाषां बाधित्वापि सम्बुद्धिलोपः प्रवर्तते इत्याहुः। अपरे एवं समाधानं कुर्वन्ति। नाम गुणात् सम्बुद्धेः एतावदेव खलु कथयति स्म, तथापि एङ्घ्रस्वासम्बुद्धेः इति उक्तवान्, तर्हि एतादृशवचनकरणेन तत्र सन्निपातपरिभाषां बाधित्वापि सम्बुद्धिलोपः प्रवर्तते। नाम अत्र सन्निपातपरिभाषायाः प्रवृत्तिरेव न भवति, प्राप्तिः भवति, परन्तु तस्याः बाधो भवति, बाधित्वापि सम्बुद्धिलोपः प्रवर्तते इत्याहुः इति कथयन्ति। नाम तेषां मते वस्तुतः तत्र नाम गुणात् सम्बुद्धेः इत्यपि यदि उच्यते तर्हि अपि चलति, कार्यं भवति स्म। यतोहि यदि अभिन्नः कश्चन गुणवर्णः इकारः उकारः वा तत्र भवति, नैव अभिन्नः यदि कश्चन गुणरहितः वर्णः अपि तत्र इकारः उकारः वा भवति, सः अपि तत्र एकारत्वेन ओकारत्वेन वा गुणं प्राप्नोत्येव। अतः गुणात् कथञ्चिदपि परतः सम्बुद्धेः लोपः भवितुम् अर्हति स्म, तथापि तथा रीत्या सूत्रं न कृतवान्, परन्तु एङ्घ्रस्वासम्बुद्धेः इत्येवं रीत्या सूत्रं कृतवान्। तत्र उक्तम्, एङ्घ्रस्वात् इत्युक्तेः सन्निपातपरिभाषां बाधित्वापि सम्बुद्धिलोपः प्रवर्तते इत्याहुः। नाम सम्बुद्धिलोपः प्रवर्तते एव इति कथितवन्तः इति कथयन्ति। नाम सन्निपातपरिभाषायाः अत्र प्रवृत्तिः नास्ति, तस्याः प्रवृत्तिरेव नास्ति, तर्हि तु सम्बुद्धिलोपे सुतरां क्लेशः एव नास्ति। परन्तु प्रवृत्तिः अस्ति इत्यपि यदि केनापि उच्यते, तथापि अत्र विघातत्वं किमपि नास्ति भोः, तस्य लोपः भवति, लोपानन्तरं प्रत्ययलक्षणम् आश्रित्य तस्य तत्रैव स्थितिः भवति, न दृश्यते तावदेव। एवं खलु।
अग्रे पुनः अत्र विचारान्तरमस्ति। एतान् विचारान् केवलं शृण्वन्तु। मूले यावान् विषयः उक्तः वर्तते, यानि रूपाणि वर्तन्ते उक्तानि, तेषां तु स्पष्टीकरणम् अस्माभिः कृतमेव। पुनः अग्रे कञ्चन विशिष्टं मूले अनुक्तमपि विचारं विचारयन् अस्ति व्याख्याता, तदपि शृणुमः। कथयति, न च जसि सयः इति कथम्, शाकल्यलोपः कृतः वर्तते, सय इति कथम् उक्तवान् वर्तते। वस्तुतः सयः इति कथम्, अन्तर्वर्तिविभक्त्या से इत्यस्य पदत्वेन अयादेशं बाधित्वा एवं किल, तत्र सयः इत्यत्र जसि परतः अपि गुणः न स्यात् इति आपत्तिः प्रकट्यमाना वर्तते। न च जसि सयः इति कथं, नैव नैव नैव, जसि परतः अयादेशः खलु भवति, सत्यं। से जस्, से अस्, सय अस्, अत्र गुणप्रसङ्गः अस्ति वा? स इ अनयोः इनासहितः इति खलु विग्रहः कृतः, स इ अनयोः गुणः कृतः वर्तते। सम्यक्, अस्तु, रूपसिद्धिः अस्माकं बुद्धौ वर्तते। अग्रे किं कथयति पश्यामः। कथयति, आं, तत्र इनासहितः इत्यत्र सः स्थाने स आदेशः, स इ टा इति खलु स्थितिः भवति। टा इत्यस्य सुबोधातुप्रातिपदिकयोः इत्यनेन लुप् विधीयते। सः टा अन्तर्वर्तिविभक्तिः वर्तते अत्र, यस्याः अन्तर्दहनम् अर्थात् लोपः जातः वर्तते, अदर्शनं जातं वर्तते। कथयति, अन्तर्वर्तिविभक्त्या से इत्यस्य पदत्वेन अयादेशं बाधित्वा एङः पदान्तात् इति पूर्वरूपापत्तेः इति वाच्यं। से अस्, अत्र से इत्यत्र पदस्य अन्ते वर्तते कः, एकारः। कथम्, अन्तर्वर्तिनीं विभक्तिम् आश्रित्य। अन्तर्वर्तिनी विभक्ति का, समासे विद्यमाना टा इति, प्रत्ययलोपे प्रत्ययलक्षणम्, अतः पदान्तत्वं पदत्वं से इत्यस्य सिद्ध्यति मूलप्रातिपदिकस्य एव, यस्मात् जस् विहितः वर्तते। तथा चेत् एङः पदान्तादति, पदान्तात् एङः अतिपरतः पूर्वपरयोः स्थाने पूर्वरूपं भवति इति तस्य अर्थः। तथा चेत् से अति इत्यवस्थायां, क्षन्तव्य, से अस् इत्यवस्थायां सेस् सस्य ऋतुविसर्गे सति सेः इत्येव रूपं बहुवचने अपि स्यात्, अनिष्टं। तन्न च वाच्यम् इति उच्यमानं वर्तते। नाम तथा न वक्तव्यं। कुतः, कथयति, उत्तरपदत्वे जावदादिविधौ तदन्तविधिर् नास्ति इति अग्रे पठिष्यते। शब्दाधिकारे एव इदं वार्तिकम् अग्रे पठिष्यते। उत्तरपदत्वे जावदादिविधौ इति प्रतिषेधः। नाम उत्तरपदत्वे सति अपदादिविधौ च तत्र प्रत्ययलक्षणं न भवति, प्रत्ययलक्षणस्य निषेधः उच्यते। इदं वार्तिकं वर्तते, अग्रे पठिष्यते अस्माभिः। तर्हि अत्र प्रत्ययलक्षणस्य निषेधात् से इत्यस्य पदत्वमेव नास्ति। पदत्वं नास्ति तर्हि एकारः पदस्य अन्ते न लभ्यते, पदस्य अन्ते एकारः नास्ति तर्हि एङः पदान्तादति इत्यनेन पूर्वरूपमपि न भवितुमर्हति इति भावः। सम्यक्, इदं वार्तिकम् अग्रे पठिष्यते। सद्यः एतेन अत्र प्रत्ययलक्षणत्वं पदान्ते अत्र न भवति इति बुद्धौ स्थापनीयं। समीचीनम्। उत्तरपदत्वं स्यात्, उत्तरपदत्वम् अत्र इ अस्ति एव, एकमेव पदं चेत् तर्हि तु कदाचित् प्रत्ययलक्षणत्वं भवति, परन्तु अत्र इ इति, स इ अनयोः खलु गुणः कृतः। स इति पूर्वपदमस्ति, इ इति उत्तरपदं वर्तते। अतः अत्र एतादृशस्थितौ प्रत्ययलोपे प्रत्ययलक्षणं न भवति इति भावः। सम्यक्, अग्रे कथयति, उत्तरपदस्य तद्घटितस्य वा पदत्वे, अर्थमपि कथयन् अस्ति, पश्यन्तु। उत्तरपदत्वे जावदादिविधौ तदन्तविधिर् नास्ति, क्षन्तव्य, प्रत्ययलक्षणं नास्ति इति वार्तिकस्य अर्थमपि कथयन् अस्ति।
किं कथयति उत्तरपदस्य तद्घटितस्य वा पदत्वे उत्तरतः यद् पदं वर्तते पूर्वपदम् उत्तरपदं यद् वर्तते तद्घटितस्य वा पदत्वे नाम उत्तरपदघटितत्वं नाम उत्तरपदसहितस्य पदत्वे सति पदत्वे कर्तव्ये अन्तर्वर्तिविभक्तेः प्रत्ययलक्षणं नास्ति इति हि तदर्थः अन्तर्वर्तिविभक्तेः प्रत्ययलक्षणत्वं न भवति इति अस्य वचनस्य अर्थः भवति। एवं खलु? अग्रे कथयति तर्हि नाम एषः अपरः यः कश्चन पूर्वपक्षः आसीत् तस्यापि निरासः कृतः। अधुना कञ्चन अन्यं विचारं कथयति पङ्क्तिद्वयेन। किं कथयति? सेना सेवकादिशब्दगतस्य से इत्यस्य अनुकरणं वा अस्तु, तत्र जसि अयादेशस्य निर्बाधत्वात् इति। सेना इत्यस्य एकदेशः कः? से। वस्तुतः शब्दः कः? सेना। तस्य यः एकदेशः वर्तते से, तस्य अनुकरणं यदि वयं कुर्मः, अपि च सेवकः तस्य एकदेशः यः वर्तते से, तस्य यदि अनुकरणं कुर्मः, कथयति इत्यादिशब्दगतस्य से इत्यस्य अनुकरणं वा अस्तु, तत्र जसि अयादेशस्य निर्बाधत्वात्। तत्र जस् परतः वर्तते यदि, तत्र तु अयादेशः निर्बाधः एव खलु, वा न वा? तत्र तु इनासः एवं रीत्या समासं कृत्वा उत्तरपदस्य सम्प्राप्तिं कृत्वा से इति पदं न लब्धं वर्तते खलु। तत्र सेना इत्यस्य यः एकदेशः से, सेवका सेवा वा अथवा सेवकः इत्यस्य वा एकदेशः यः से, तस्य अनुकरणं विधाय अस्माभिः तत्र जसि परतः कथञ्चिदपि तत्र यण् वारयितुं न शक्यः। समासेऽपि यण् वारयितुं न शक्यः। तत्र प्रत्ययलक्षणं न भवति इति साक्षात् उक्तमेव खलु। उत्तरपदत्वे चापदादिविधौ तदन्तविधिर्नास्ति इति साक्षात् उक्तमेव खलु। तच्च अनुपदमेव मूले अग्रे व्याख्यास्यते, वक्ष्यते। समीचीनम्। अधुना कथयति व्याख्याता इत्येदन्ताः, अर्थात् एते एकारान्ताः शब्दाः एतावता अस्माभिः चर्चिताः इति भावः। समीचीनम्। ततः इदानीं प्रत्याहारवर्णक्रमे एवम् अयौच् आदौ एकारान्तः दृष्टाः। इदानीम् ओकारान्तानां क्रमः वर्तते। ओकारान्ताः शब्दाः अधुना अस्माभिः पठ्यन्ते। तत्र कथयति अथ ओदन्ताः निरूप्यन्ते। व्याख्याता कथयति ओकारान्ताः निरूप्यन्ते इति भावः। समीचीनम्। तत्र कथयति गो स् इति स्थिते गो शब्दः स्वीकृतः ओकारान्तेषु। सुप्रत्ययः तस्य स इति अवशिष्यते। गो स् इति स्थिते गोतोणित् सूत्रमारभ्यते अग्रे किं गोतोणित् इति। तत्र सूत्रे द्वे पदे स्तः। प्रथमं पदं गोतः, पञ्चमी विभक्तेः एकवचनान्तम् इदं पदं भवति। ततः णित् णितिति प्रथमान्तं, प्रथमाविभक्तेः एकवचनान्तं पदं भवति। आहत्य द्वे पदे अस्मिन् सूत्रे भवतः। समीचीनम्। प्रकृतसूत्रं प्रति इतोत्सर्वनामस्थाने तद् व्याख्याता कथयन्नस्ति। गोतः इति तपरकरणम् आदौ कथयति, नाम गोतः इत्यत्र तपरकरणं वर्तते। तदनन्तरम् इतोत्सर्वनामस्थाने इत्यतः सर्वनामस्थाने इत्यनुवर्तते। कथयति इत्यनुवृत्तं प्रथमतया विपरिणम्यते।
तत्र सप्तम्यन्ततया वर्तते। अत्र सर्वनामस्थानम् इत्येवं प्रथमा विभक्त्यन्ततया विपरिणामं स्वीकृत्य आयाति इति भावः। समीचीनं। वयं पश्यन्तः स्मः अङ्गाधिकारे एव इदमपि सूत्रं तत्र पठितं भवति। सप्तमाध्यायस्य प्रथमपादस्य 90तमं सूत्रं भवति। कथयति अग्रे तदाह नाम सूत्रार्थमाह गोशब्दादित्यादिना मूले पश्यन्तु। व्याख्यात्र अग्रे च उक्तं णिद्वत् स्यादिति मूले पश्यन्तु। गोशब्दात् परं सर्वनामस्थानं णिद्वत् स्यात् इति। गोशब्दः यः वर्तते ततः परतः सर्वनामस्थानसंज्ञकः यः वर्तते, सर्वनामस्थानसंज्ञा च सु औजस् अम् औट् शस् इति एतेषाम् एव भवति यदि एते नपुंसकलिङ्गशब्दात् न विहिताः स्युः तर्हि, अर्थात् पुल्लिङ्गात् स्त्रीलिङ्गात् च विहितानामेव एतेषां सर्वनामसंज्ञा भवति इति सुडनपुंसकस्य इत्यत्र अस्माभिः विस्तरेण पठितम्। समीचीनं। कथयति णिद्वत् स्यात्, तत्र व्याख्यातः कथयति णितिपरे यत् कार्यं तत् कार्यकारी इत्यर्थः। नाम अतिदेशः अयम्। नाम णितिपरतः यत् कार्यं भवति तत्कार्यमेव एतेषु परतः अपि भविष्यति। नाम एते णितः परन्तु णिद्वद्भावातिदेशः एतेषु क्रियते। यः यथा नास्ति तस्य तथात्वेन करणम् अतिदेशः। एवं खलु। ततः तत्र प्रथमपुरुषस्य एकवचनस्य रूपं साध्यते गौः। व्याख्यातः कथयति णिद्वत्वे नाम गोशब्दात् सुप्रत्ययः भवति। गोस् इति स्थिते इत्येवम् आरब्धवान् खलु व्याख्यातः प्रक्रियां। तदेव णिद्वत्वे नाम सः सुप्रत्ययः यः तस्मिन् णिद्वद्भावः आरोपितः। णिद्वत्वे अचोङ्यणिति वृद्धिः औकारः। अचोङ्यणिति इत्यनेन औ इति वृद्धिवर्णः भवति इति। गौ स कथयति ऋत्वविसर्गौ इति भावः। नाम स इत्यस्य स्थाने ऋत्वं तस्य च विसर्गः गौः इति तत्र सिद्ध्यति इति भावः। समीचीनं। द्विवचने गावौ ओ स्थाने औ इति अचुण्यणिति इति च सूत्रं पूर्वम् अस्माभिः पठितमेव। द्विवचने औ इति प्रत्ययः भवति, गोशब्दस्य ओकारस्य स्थाने औ इति भवति। गौ औ इति स्थितिः जायते। गौ औ इत्यवस्थायां गौ इत्यस्य यः औकारः वर्तते तस्य स्थाने आवादेशः ग आव औ गावौ इति सिद्ध्यति। समीचीनं। बहुवचने गावः गौ जस् तस्य अवशिष्यते अस्। गौ अस् इत्यवस्थायाम् औ इत्यस्य स्थाने आवादेशः ग आव अस् गावस् सुसस्य ऋत्वविसर्गे सति गावः। तदेव गोशब्दः अत्रापि मूलतः भवति, तस्य णिद्वद्भावे सति वृद्धिः भवति इति भावः। तदेव व्याख्यातः कथयन् अस्ति णिद्वत्वे वृद्धिः आवादेशश्च इति भावः। णिद्वत्वे सति वृद्धिः भवति, आवादेशः च भवति इति भावः। समीचीनं। ततः तत्र कथयति हे गौः सम्बुद्धौ कथयति रूपम् अग्रिमं गोशब्दस्य सम्बुद्धिरूपं कथयति। हे गौः नाम गोशब्दः भवति, तस्मात् सुप्रत्ययः भवति। कथयति वृद्धौ एङः परत्वाभावान् न सम्बुद्धिलोपः इति। एवं खलु। नाम तत्र गोतोणिति इत्यनेन किमुच्यते?
गोशब्दात् परं सर्वनामस्थानं णिद्वत् स्यात् इति खलु उच्यते। तर्हि तत्र वृद्धिः आदौ क्रियते सम्बोधने अपि सुप्रत्यये परतः वृद्धिः आदौ भवति। केन? अचुण्यणिति इत्यनेन। यतः णिद्वद्भावस्तु कृतः एव वर्तते वा न वा? णिद्वद्भावः कृतः एव वर्तते, अतः इदानीम् एङ् अन्तेन लभ्यते। औकारः च एङ् प्रत्याहारे नान्तर्भवति। एवं खलु? औकारः एकारेण अन्तर्भवति। औकारः एकारेण अन्तर्भवति इति कृत्वा सम्बुद्धिलोपः न भवति, सम्बुद्धिः तथैव तिष्ठति। अतः सुप्रत्ययः सम्बुद्धिभूतः यः तस्य सकारस्य रुत्वं विसर्गः च भवति। हे गौः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे कथयति। अग्रे द्वितीयाविभक्तेः चर्चां करोति, परन्तु ततः पूर्वम् अत्र सम्बुद्धौ नाम सम्बोधने द्विवचने किं रूपं? गावौ, तावदेव। हे गावौ। बहुवचने च किं रूपं? हे गावः इत्येवं रीत्या। समीचीनं। तत्र यद्यपि द्वितीयाविभक्तेः आरम्भः कर्तव्यः वर्तते, तदर्थम् अग्रिमं सूत्रं पठनीयं वर्तते, परन्तु तस्य सूत्रस्य यत्र अपेक्षा वर्तते तादृशीं स्थितिम् आदौ अस्माकं कृते बोधयन् वर्तते व्याख्याता। पश्यन्तु किं कथयति। अमि अर्थात् द्वितीयाविभक्तेः एकवचनं यदा परतः भवति तदा, अमि अर्थात् अम् इति प्रत्ययः यदा परतः भवति तदा कथयति। अमि गो अम् इति स्थिते णिद्वत्वात् णिद्वद्भावात् वृद्धौ प्राप्तायां वृद्धिः अत्र प्राप्ता भवति। एवं खलु? परन्तु सा वृद्धिः नापेक्षिता, अत्र तु कार्यं किञ्चित् भिन्नमेव अपेक्षितम्। अतः तद्भिन्नकार्यार्थम् अग्रिमं सूत्रमत्र आरभ्यते। तच्च सूत्रं भवति एवं। कथम्? औतोंशसोः इति। तत्र सूत्रस्य पदच्छेदः सर्वादौ अस्माभिः वर्तते द्रष्टव्यः। सम्यक्। तत्र औतः एवं खलु इति प्रथमं पदं भवति। इत्यत्र पञ्चमी विभक्तिः एकवचनं च भवति। द्वितीयं पदं भवति अंशसोः। अत्र सप्तमी विभक्तिः भवति। ओतः न, ततः अपि प्रथमं पदमत्र वक्ष्यते अग्रे व्याख्यात्र। पश्यन्तु आ इति छेदः। अतः अत्र प्रथमं पदं किं वर्तते? आ। दीर्घः आ इति भवति खलु? सः अत्र प्रथमं पदं वर्तते, अथवा आ इति अत्र प्रथमं पदं वर्तते। आ प्रथमायाः लुक् तत्र मन्तव्यः। तदनन्तरं द्वितीयं पदं वर्तते अत्र क्षन्तव्य ओतः। तत्र पञ्चमी विभक्तिः वर्तते। पञ्चमी विभक्तेः एकवचनं वर्तते ओत् इति शब्दस्य। आ ओतः इत्यत्र अनयोः उभयोः तत्र सवर्णदीर्घः क्षन्तव्यः, वृद्धिः भवति। अतः औतः इति श्रूयते। वस्तुतः आ ओतः एवं रीत्या वर्तते। तृतीयं पदं भवति अंशसोः इति। इदं सप्तम्यन्तं, सप्तमी विभक्तेः द्विवचनान्तं भवति। अं च शश्च अंशसौ, तयोः अंशसोः इत्येवम् अत्र विग्रहः क्रियते। समीचीनम्। ततः अत्र किं किम् अनुवर्तते इत्यपि अस्ति द्रष्टव्यम्।
प्रकृते इको एणचि इत्यस्मात् अचि इत्यस्य अनुवर्तनं भवति, तदग्रे वक्ष्यते व्याख्यात्र। अपि च एकः पूर्वपरयोः इत्यस्य अधिकारः वर्तते। ततः पूर्वं कथयति छेद इति। मूले पश्यन्तु, आ ओतः इति छेदः। अत्र औतः इति नास्ति, आ ओतः इति वर्तते। आ ओ इत्यनयोः अत्र वृद्धिविधानं वर्तते, नाम वृद्धेः अनन्तरं तत्र औतः इति श्रूयते। कथयति आ ओत इति छेदः व्याख्यानादिति भावः। नाम व्याख्यानात् तथा पदच्छेदः अत्र मन्यते। व्याख्यानञ्च लक्ष्यं दृष्ट्वैव भवति इति भावः। अग्रे उच्यते ओत इति तप्रकरणम्। ओतः इति यद् वर्तते तत्र तप्रकरणं वर्तते, ओकारादित्यर्थः। नाम ओ इत्यस्मात् वर्णात्। अग्रे कथयति अंशश्च अंशसु तयोः इति विग्रहः, इतरेतरयोः द्वन्द्वः भवति इति पूर्वम् उक्तमेव। अग्रे कथयति अवयवषष्ठ्यन्तमेतत्। अंशसोः इत्यत्र या षष्ठी, सा षष्ठी स्थानषष्ठी तु न, परन्तु अवयवषष्ठी तत्र एषा वर्तते, अवयवषष्ठ्यन्तमिदं भवति। अग्रे कथयति इको एणचि इत्यतः अचीत्यनुवर्तते। तस्मात् सूत्रात् अचि इत्यस्य पदस्य अनुवर्तनं भवति। एकः पूर्वयोः इति अधिकारः अत्र लभ्यते। सम्यक्। तदाह ओकारादित्यादिना इति। मूले पश्यन्तु, ओकारात् अंशसोः अचिपरे, ओ इत्यस्मात् वर्णात् यदा अम् अपि च शस् इत्यनयोः अच् यदा परतः भवति तदा शसः अपि अस् अवशिष्यते इति वयं जानीमः। एवं खलु, ओकारात् अंशसोः अचिपरे आकारः एकादेशः स्यात्, अर्थात् ओ अ। अम् इत्यस्य यः अ, शस् इत्यस्य च यः अ, ततः च पूर्वं यः ओ, तयोः ओ अ इत्यनयोः स्थाने आ इति एकादेशः भवति। समीचीनम्। अपि च इदं तदेव णिद्वद्भावात् वृद्धिः या प्राप्ता आसीत् अचुण्यणिति, तस्याः वृद्धेः बाधनाय इदम् आरब्धं वर्तते। अयम् एकादेशः आरब्धः वर्तते प्रकृतस्थले। सम्यक्। उदाहरणस्य उपस्थापनात् पूर्वं तत्र केचन विचाराः मूले अपि व्याख्यात्रा चापि क्रियमाणाः वर्तन्ते। तत्र अग्रे कथयति शस् इति सुबेव गृह्यते, सु औजसं मोक्षस् इति सुप्सु अथवा ये सुपः ये वर्तन्ते अथवा यः सुप् प्रत्याहारः वर्तते तस्मिन् यः शस् इति सुप् सः सुबेव अत्र गृह्यते, न तु बफल्पार्थात् इति तद्धितशस्। अग्रे तद्धितेषु एकं सूत्रं पठिष्यते अस्माभिः। बफल्पार्थात् छस्कारकादन्यतरस्याम् इति पठिष्यते। तद्धितः शस् प्रत्ययस्तु अत्र न। कुतः? अचीत्यनुवृत्तेः। नाम इको एणचि इत्यस्मात् अचि अत्र अनुवर्तते, अतः अचीति अनुवृत्तिसामर्थ्यात् प्रकृते तादृशः एव शस् स्वीकर्तुं शक्यः यस्य अस् अवशिष्यते। तद्धितेषु पठितस्य शसः तु अस् न अवशिष्यते, तत्र विद्यमानस्य शकारस्य इति संज्ञैव न भवति। कुतः न भवति तद् कथयति अग्रे। तद्धितस्य च शसः अजादित्वासम्भवात्, नाम तस्य अजादित्वस्य असम्भवः वर्तते। कुतः? लशक्व तद्धिते इति तद्धितपर्युदासात्। लशकु अतद्धिते इति तत्र उक्तं, नाम न तद्धिते। तद्धितस्य पर्युदासः निषेधः उक्तः वर्तते, अतः इति भावः। अतः तद्धितेषु विद्यमानः शस् अत्र गृहीतुं न शक्यते औतोंशसोः इत्यत्र। अत्र तु
सुपि प्रत्याहारे विद्यमानः प्रथमाविभक्तेः द्विवचनप्रत्ययः यः शस् इति स एव विहीतुं शक्यः इति भावः। समीचीनम्। अग्रे कथयति ननु आमाम् इति एकः विचारः अत्र सम्पन्नः। तदेव अत्र अस्माभिः स्पष्टतया ज्ञातः अयं च विचारः। इदानीम् अग्रे विचारः अस्ति। मूले तत्र काचित् पङ्क्तिः सूत्रार्थानन्तरं या उक्ता वर्तते तस्याः अवतरणिका उच्यमाना वर्तते। अतः एषा अवतरणिका सम्यक् श्रोतव्या, सम्यक् धरणीया, सम्यक् धारणीया वा। ततः एव मूले या पङ्क्तिः उक्ता वर्तते तस्याः स्पष्टीकरणम् अस्माकं स्यात्। कथयति किं कथयति इति चेत् ननु चियचयने लङ् अर्थात् चियचयने इति कश्चन धातुः स्वादिगणस्थः धातुः। स्वादिभ्यश्नुः श्नु इति विकरणप्रत्ययः भवति। चि इति अवशिष्यते धातोः। कथयति चियचयने लङ् अडागमः नाम लङि सति अडागमः लुङ् लङ् लृङ् शब्दात्तः। अतः चि लङ् अचि लङ् उत्तमपुरुषः मिप् उत्तमपुरुषस्य एकवचने मिप् प्रत्ययः भवति। अचिमि तस्थस्थमिपान्तान्तामः इति तस्य अमादेशः नाम मिपः अमादेशः अचि अम् श्नुर्विकरणः अर्थात् स्वादिभ्यश्नुः इत्यनेन सूत्रेण श्नु इति विकरणप्रत्ययः भवति। तस्य किमवशिष्यते नु का स्थितिर् जायते अ चि नु मि एवं खलु। सार्वधातुकार्धधातुके इति गुणः उकारः इति गुणः ओकारः नाम चिनु इत्यत्र नु इति यः वर्तते तस्य गुणः ओकारः भवति। का स्थितिः जायते अचिनो म तदेव कथयति नाम मि इत्यस्य स्थाने अमादेशः जातः वर्तते। अतः अचिनो अम् इति अचिनो म इति न अचिनो अम् कथयति इति स्थिते अवादेशं बाधित्वा नाम अत्र ओकारस्य अवादेशः क्रियते केन एचो यवायावः। ततः अचिन् अव् अम् अचिनवम् इति रूपं सिद्धं भवति। एवं खलु। अतः इदम् उत्तमपुरुषस्य एकवचने रूपं सिद्धं भवति। परन्तु तस्यां स्थितौ नाम अचिनो अम् इति स्थिते अवादेशं बाधित्वा नाम अवादेशः यः वर्तते तस्य बाधं कृत्वा औतोंशसोः इत्यात्वे औतोंशसोः इत्यनेन सूत्रेण आत्वं क्रियते। एवं खलु। इति आत्वे नाम एतेन सूत्रेण तत्र किमुक्तं सूत्रस्य अर्थः कः ओकारात् अंशसोः अचि। अत्र चिनो इति ओकारात् परतः अम् इत्यस्य अ अस्ति एव खलु। अतः ओ अ अनयोः स्थाने आत्वं स्यात्। तर्हि का स्थितिः स्यात् अचिन् आम् अचिनाम् इति अनिष्टं रूपं स्यात्। तदेव कथयति इति स्यादित्यतः इति अनिष्टं रूपं स्यात्। अतः अत्र विद्यमाने अमि परतः तस्य अमः अकारस्य ततः पूर्वं विद्यमानस्य च ओकारस्य अनयोः द्वयोः अपि स्थाने आ इति एकादेशः न स्यात्। तदर्थं तत्र आह किमाह शसेति मूले पश्यन्तु शसा साहचर्यात् सुवेव अं गृह्यते इति। नाम यदा अयं निश्चयः जायते यत् शस् अत्र सुप् वर्तते तर्हि तत् साहचर्ये यः पठितः वर्तते सः अपि सुबेव भवति। सहचरितयोः सहचरितस्य एव ग्रहणम् इति न्यायः अपि वर्तते। परिभाषा वर्तते अग्रे पठिष्यते। अतः प्रकृते तत्र तिङ्क्षु मिपः स्थाने यः अमादेशः विहितः
सः अत्र नास्ति। एषः तु सुप्सु विद्यमानः अम् अस्ति द्वितीयाविभक्तेः एकवचनान्तः सूत्रे अं शसोः इत्यत्र अम् इति कुतः? शसः साहचर्यात्। यतः शस्तत्र सुबेव वर्तते, तत्र च अस्माभिः व्याख्यानं कृतमेव। नाम अत्र विद्यमानः यः शस् वर्तते सः तद्धितः नास्ति। कुतः? अत्र अचि इत्यनुवर्तते। अतः यदा अयं निश्चयः जातः शस् इति, तत्र सुबेव वर्तते, तर्हि तत्साहचर्ये पठितः अमपि तत्र सुबेव वर्तते। सः न तिङादेशः इति भावः। न तिङादेशः न तिङ्वा। समीचीनम् इति सैद्धान्तिकः कश्चन विचारः अत्र मूले कृतः। समीचीनम्। ततः अत्र अग्रे रूपम् इदानीं साध्यते। द्वितीयाविभक्तेः एकवचनस्य उदाहरणम् अधुना साध्यते। सैद्धान्तिकः विचारः यावान् आसीत् सः कृतः। सूत्रार्थस्य अतीव सूक्ष्मतया अस्माकं बुद्धौ प्रवेशः कारितः ग्रन्थकारेण। सम्यक् कथयति गामिति कथयति गो अम् इति स्थितिः भवति। तत्र कथयति परापि अचौण्यणिति वृद्धिरिह न भवति। वस्तुतः अचौण्यणिति परत्वं भजते औतोंशसोः इत्यस्यापेक्षया। अतः परापि अचौण्यणिति वृद्धिः इह अर्थात् अत्र न भवति इति। सम्यक्। कुतः न भवति तत् कथयति। आत्वस्य निरवकाशतया, नाम एतेन यदा आत्वं विधीयते औतोंशसोः इत्यनेन, आत्वस्य निरवकाशतया तदपवादत्वादिति भाष्यम्। यदि औतोंशसोः इत्यनेन विहितं यदा आत्वम् अथवा विधीयमानं यदा आत्वं तस्यापि यदि बाधः स्यात् तर्हि तु तद्व्यर्थं स्यात्। व्यर्थं सद् ज्ञापयति यत् इदम् आत्वं वृद्धेः बाधकं भवति इति। एवं खलु? अतः अयञ्च विचारः भाष्ये स्पष्टः वर्तते इति भावः। समीचीनं। तर्हि तदेव गो अम् इत्यवस्थायाम् ओ अ इत्यनयोः आ इति एकादेशः भवति। ग आम् गाम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः न हि वृद्धिविषयादन्यत्र आत्वस्य प्रवृत्तिरस्तीति तदाशयः। नाम वृद्धिविषयात् अन्यत्र आत्वस्य प्रवृत्तिः नास्ति इति तत्र भाष्ये उक्तस्य वचनस्य आशयः। न च द्योशब्दात् अमि आत्वं सावकाशम्। द्योशब्दात् अमि परतः आत्वं भविष्यत्येव खलु। अतः कथं निरवकाशत्वम् इत्युच्यते? एवं खलु। कथयति गोतोणिति णित्वस्य तत्र अभावे वृद्धेः अप्रसक्तेरिति वाच्यम् इत्यपि न वक्तव्यं। नाम न च द्योशब्दात् आत्वं सावकाशं, नाम द्योशब्दात् आत्वं सावकाशं भवति। कुतः? गोतोणिति णित्वस्य तत्र अभावे वृद्धेः अप्रसक्तेरिति भावः। नाम वृद्धेः तत्र प्रवृत्तिरेव न भवति भोः। यतः णितोद्भावस्तु गोशब्दविषये एव वर्तते, तदपि न वाच्यं। कुतः? कथयति अस्मादेव भाष्यात्, नाम भाष्ये यदुक्तं वर्तते, नाम अपवादत्वम् औतोंशसोः इत्यस्य वर्तते इति। अस्मादेव भाष्यात् ओतोणिति णित्वस्य वक्ष्यमाणत्वेन तस्यापि वृद्धिविषयत्वादिति भावः इति। नाम भाष्ये गोतोणिति न वक्तव्यम्, ओतोणिति वक्तव्यम्। अतः णित्वस्य वक्ष्यमाणं, नाम तत्र शब्दात् परतः विद्यमानस्यापि सर्वनामस्थानस्य णिद्वत् भावः वक्ष्यते, तस्यापि वक्ष्यमाणत्वात् तस्य णित्वस्य णिद्वद्भावस्य वक्ष्यमाणत्वात् तस्यापि वृद्धिविषयत्वादिति भावः। तस्यापि वृद्धिविषयत्वं भवत्येव। आसां पङ्क्तीनां, नाम इतः या द्वित्राः पङ्क्तयः इमाः पठिताः,
न हि वृद्धिविषयादन्यत्र इत्यतः। इमाः पङ्क्तयः स्पष्टीकर्तुं शक्यन्ते इतोपि यदा वयं गोतोणित् इति सूत्रस्थं विचारम् अग्रे द्रक्ष्यामः। शब्दस्य सिद्धिं यदा करिष्यामः। सद्यः अत्र एतावता विवरणेन इदम् अस्माभिः बुद्धौ स्थापनीयं यत् तत्र यः णिद्वद्भावः वर्तते, क्षन्तव्यः, यः औतोंशसो इत्यनेन यः आ इति एकादेशः विधीयते, तम् आ इति एकादेशं तत्र परः अपि परापि वृद्धिः न बाधते। अचोन्यणित् इति परापि वृद्धिः तम् एकादेशं प्रबाध्य न प्रवर्तते इति भावः। भाष्यं तत्र प्रमाणं भवति इति भावः। एवं खलु। ततः तत्र अग्रे उच्यते गा इति। तत्र प्रथमा अंशसोः इत्युक्तं खलु। आम्, द्वितीयाविभक्तेः एकवचनस्य रूपं तु साधितं गां, द्विवचने तु पूर्वदेव गावौ इति भविष्यति। यतः तत्र आ इति एकादेशः नोक्तः, सः तु अमि शसि च परत एव उक्तः। एवं तर्हि गावौ इति रूपं द्विवचने तदेव णिद्वद्भावः भवति। अतः अचुन्यणित् इत्यनेन ओ स्थाने औ इति वृद्धिः भवति। गौ औ आवादेशः गाव औ गावौ इति पूर्ववत्, अर्थात् प्रथमाविभक्तेः द्विवचनवद् अत्रापि रूपं भवति इति भावः। समीचीनं। ततः बहुवचने रूपम् उच्यते गा इति। मूले उक्तं गाः इति कथयति। असर्वनामस्थानत्वात् न णिद्वत्वम्, अत्र णिद्वद्भावः एव न प्राप्नोति। यतः शस् इति प्रत्ययः यः, तस्य सर्वनामस्थानसंज्ञा नास्ति। अतः समीचीनं। ततः प्रकृते तत्र यः गा नाम गो शब्दात् परतः यः शस् वर्तते तस्य अस् अवशिष्यते, तस्य च यः अकारः वर्तते, अर्थात् गो शब्दस्य ओकारः, शसः यः अकारः, अनयोः स्थाने आ इति एकादेशः भवत्येव। का स्थितिः जायते? ग आ स् मेलनेन गास् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः सस्य ऋत्वविसर्गे सति गाः इति सिद्ध्यति। कथयति? नापि वृद्धिः, णिद्वद्भावः एव नास्ति तर्हि वृद्धिरपि कुतः? अतः अग्रे कथयति औतोंशसः इत्यात्वम् इति भावः, तेन आत्वमेव भवति इति भावः। अग्रे कथयति तादावचि अवादेशं मत्वा आह। नाम विभक्तिद्वयम् एतावता सिद्धं। तृतीया विभक्तिः, तत्रापि तृतीयातः आरभ्य यत्र यत्र अग्रे अजादिः विभक्तिः आयास्यति तत्र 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 अवादेशः भविष्यति तावदेव। तत्र उक्तं गवागवे इत्यादि। अतः तत्र तृतीयाविभक्तेः एकवचने तत्र अवादेशः भवति। गो टा इत्यवस्थायाम् आ इति अग्रे अस्ति, अतः तत्र गो इत्यस्य ओकारस्य स्थाने अवादेशः गव आ गवा इति रूपं सिद्धं भवति। इतः अग्रे विद्यमानानि यानि रूपाणि वर्तन्ते तानि रूपाणि वयम् अग्रिमे पाठे पठिष्यामः।
अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। मङ्गलं कुर्मः मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च अजन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 89तमः पाठः अथवा 89तः पाठः सम्पन्नतां गतः। तत्र यद्यपि अस्य प्रकरणस्य इतोपि एकमेव सूत्रं अवशिष्टं वर्तते, तद् वयम् अग्रिमे पाठे पठिष्यामः अन्याश्च विचारान्। नमः सर्वेभ्यः श्रोतृभ्यः।